नमस्कार, मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आप सभी विद्वज्जन, सभी छात्र छात्राओं का हार्दिक स्वागत करता हूं। यदि आप मेरे चैनल पे पहली बार आए हों तो मेरे चैनल को सब्सक्राइब लाइक कर लें, जिससे संस्कृत के सभी ग्रंथों का पंक्तिशः अध्ययन एवं विशिष्ट व्याख्यान को सुन सकें, श्रवण कर सकें, उसका लाभ उठा सकें। संस्कृत के प्रचार प्रसार के लिए इस वीडियो को आप अधिक से अधिक शेयर करें, जिससे सभी संस्कृत अनुरागियों को इसका लाभ मिल सके। आज के विशिष्ट वक्ता का मैं संस्कृत सौर्यम चैनल में हृदय से हार्दिक स्वागत एवं अभिनंदन करता हूं। आइए हम एक विशिष्ट व्याख्यान की तरफ चलते हैं। धन्यवाद। हरि ओम नमो नमः सर्वेभ्यः मित्राणि विद्वांसः अस्मिन् संस्कृत शौर्यम् इति नामके आमुखपटले यावन्तः सर्वेपि विद्वांसः समुपस्थिताः अत्र संयुक्ताः सर्वेभ्यो नमो नमः। मन्ये आगतमस्ति, ध्वनि आगच्छति। सर्वे अस्य संयोजकाः डॉक्टर राजकुमार महोदयः अपि सर्वथा च संस्मर्यन्ते। सर्वे जनाः प्रणम्यन्ते। अत्र अस्माकम् अद्य यः विषयः अस्ति शब्दब्रह्ममीमांसा विषयः। तस्मिन् विषये सर्वेपि वैयाकरणाः, विद्वांसः, अन्येपि दार्शनिकाः, सर्वेपि विद्वांसः अत्र समाद्रियन्ते। अहं प्रारम्भं करोमि। सर्वप्रथमं भगवन्तं विश्वेश्वरं प्रणमामि, तां स्मरामि च। कंठे यस्य लसत्करालगरलं गंगाजलं मस्तके वामांगे गिरिराजराजतनया जाया भवानी सती नंदी स्कंद गणाधिराज सहितं श्री विश्वनाथ प्रभो काशी मंदिर संस्थितो खिल गुरुर देयात् सदा मंगलम्। यस्यांके च विभाति भूधर सुता देवापगामस्तके भाले बाल विदुर्गले च गरलम् यस्योरसि व्यालराट् सोऽयं भूति विभूषणः सुरवरः सर्वाधिपः सर्वदा सर्वः सर्वगतः शिवः शशिनिभा श्रीशंकरः पातु माम्। विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोत् भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोध समये स्वात्मानमेवाद्वयम् तस्मै श्री गुरुमूर्तये नम इदम् श्री दक्षिणामूर्तये श्री दक्षिणामूर्तये। शारदा शारदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। अद्य अस्माकं शब्दब्रह्मण विषयः अस्ति। यथा शब्दब्रह्मणोः शक्तिशक्तिमतोर् अभेदे यः विषयः अस्ति, तत्र कालिदासः रघुवंशे सर्वप्रथमं स्तौति वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। तर्हि अस्य शब्दानुशासनस्य शब्दब्रह्मणः शब्दानुशासनस्य मन्ये अहं भगवन्तं विश्वनाथं परमेश्वरं शिवमेव मूलं
यतोहि येन पाणिनिना यः शब्दानुशासनं कृतं व्याकरणम् अष्टाध्यायी विरचिता सा मूलं तु तेषां माहेश्वरसूत्राणि एव। अतएव महेश्वरं गुरुं सर्वप्रथमहं वन्दे। वन्दनं कृत्वा तत्र सर्वप्रथममेव दर्शितं तैः यत् वागर्थाविव सम्पृक्तौ वाक् तो यो अर्थः स शब्दः यः शब्दः सोऽर्थः तत्र शक्तिशक्तिमतोर् भेदः भगवती माँ पराम्बा जगदम्बा पार्वती भगवान् परमेश्वरः भगवान् शङ्करः ब्रह्म। इदानीम् अहं किं कथयामि तत्र सर्वप्रथमं यद् अस्माकं पुनः पुनः विचारः अति गभीरविचारः शब्दब्रह्मविषये। तो तत्र शब्दब्रह्मणि निष्णातः परब्रह्मादिगच्छति। परब्रह्मविषये शब्दब्रह्मविषये च अक्षरविषये च समेषां भवतां विदुषां सम्मतिः अस्ति एव। तत्र शब्दं करोति, शब्दं करोति, शब्दं कथयति, शब्दं जानाति, शब्दं व्यवहरति इत्यादि। तो या व्यावहारिक सत्ता, पारमार्थिक सत्ता, अच्छा या प्रातिभाषिकी सत्ता, तत्र द्वैत वेदान्ते समर्थिता उपगृहीता च। तत्रैव अस्माकम् एतद् व्याकरणम् अपि दर्शनं कथम् एतद् व्याकरणं कथं दर्शनं तत्र कथम् एतत् सर्वं कृतं। शब्दब्रह्मणः व्याकरणस्य दर्शनत्वं, शब्दस्य ब्रह्मणः तत्र विचारः। तत्र अहं कथयामि यत् मूर्ध्नि वर्तते अस्माकं भाष्यकारः महाभाष्यकार भगवान् पतञ्जलिः। पाणिनि वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। तो त्रिमुनि व्याकरणमस्ति। तत्र शब्दब्रह्म विषये यः विचारः वर्तते तत्र किमस्ति अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। तत्र वाक्यपदीये भर्तृहरिः प्रारम्भमेव ब्रह्मकाण्डे प्रथमा कारिका उद्धृता अस्ति ब्रह्मविषये। तत्र शब्दब्रह्मविषये एव शब्द अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरम्। अत्र एतत् केवलं स्मारितं मया। अहम् अग्रे अस्मिन् विषये वक्ष्यामि। तत्र सर्वप्रथमं यत् अस्माकं व्याकरणं व्याकरणदर्शनं किमस्ति व्याक्रियन्ते व्युत्पाद्यन्ते विविच्यन्ते प्रकृतिप्रत्यादयः असाधु शब्देभ्यः विविच्य पृथक् क्रियन्ते यत्तद् व्याकरणं व्युत्पत्तिमाश्रित्य व्याकरणं शब्दशास्त्रं शब्दानुशासनं। तर्हि व्याकरणे प्रकृतिप्रत्ययादय इत्यादीनां शब्दादिसूक्ष्मं विवेचनं प्रस्तूयते प्रकृतिप्रत्यययोः ध्वनिस्फोट्या। किन्तु शब्दापशब्दयोः आकृतिद्रव्ययोः शब्दनित्यानित्ययोः नित्यतयोः पदवाक्ययोः पदपदार्थयोः वाक्यवाक्यार्थयोः विवेचनं विश्लेषणं च व्याकरणस्य प्रयोजकत्वेन स्थियते। तत्र प्रयोजनं जानन्त्येव महाभाष्यकारेण भगवता पतञ्जलिना। तत्र व्याकरणस्य पञ्चप्रयोजनानि तत्र उक्तानि। रक्षोहागमलघ्वसन्देहाः प्रयोजनं तु वेदानां रक्षार्थम् ऊहार्थं यथास्थानम् उचितशब्दप्रयोगार्थं शास्त्राज्ञापालनार्थम् असन्देहार्थं च व्याकरणम् अध्ययनम् अनिवार्यं कृतं। तत्रापि अग्रे अन्य प्रयोजनस्यापि प्रयोजनानि उक्तानि। वंशूनां परञ्च एषा व्याकरणशास्त्रपरम्परा अतीव प्राचीना महर्षिणा साकटायनेन ऋक्तन्त्रे लिखितमस्ति। व्याकरणज्ञानं कथं ब्रह्मा बृहस्पतये प्रोवाच बृहस्पतिरिन्द्राय इन्द्रो भरद्वाजाय
भरद्वाज ऋषिभ्यः ऋषयश्च ब्राह्मणेभ्यः तत्र ब्राह्मणेभ्यः अत्र प्रदत्तम् अस्माभिः गुरुभिः प्राप्तम्। इदानीं यावत् तद् व्याकरणस्य वेदाङ्गत्वं प्रमुखम् अङ्गमस्ति इति भवन्तः जानन्ति। महाभाष्यकाराः कथयन्ति प्रधाने च कृतो यत्नः फलवान् भवति। तु वेदानां साधुज्ञानार्थं षण्णां वेदाङ्गानां ज्ञानं आवश्यकं। तत्र शिक्षाकल्पो व्याकरणं निरुक्तं छन्दसां चयः ज्योतिषामयनं चैव वेदाङ्गानि षडेव तु। तर्हि व्याकरणस्य मुखत्वं प्रतिपादितं। तर्हि शब्दाधीनं जगतः शब्दश्च मुखेनोच्चारणीयः अतः तत्साधनत्वेन व्याकरणमपि शब्दब्रह्मणो मुखरूपम्। तो शब्दब्रह्मणो मुखरूपमस्ति व्याकरणं यथा मुखं व्याकरणं स्मृतं यथा मुखसौन्दर्यार्थक तथैव व्याकरणमपि भाषायाः तथैव व्याकरणमपि परिष्कृतशब्दानां प्रयोगे साधुत्वं प्रयोगे तत्र पुण्यं साधुशब्दानां प्रयोगे धर्मः व्याकरणमेव शब्दप्रकाशनेन स्वमनोगतभावाविभाविकम् अन्तर्निहितप्रचारप्रसारण ज्ञानज्योतिश्चास्ति। अतएव पुरा व्याकरणस्य तादृशं महत्त्वम् आसीत् इदानीमपि बहुमहत्त्वं परञ्च ततः पाणिनीयव्याकरणादपि पूर्वम् अष्टौ व्याकरणानि भवन्तः सर्वे जानन्त्येव। ब्राह्मवैशानम् ऐन्द्रं च प्राजापत्यं बृहस्पतिं त्वाष्ट्रम् आपिशलं चेति पाणिनीयमथाष्टमं। तयोः व्याकरणस्य परमपावनत्वं यन्मनसा ध्यायते तद्वाचा वदति तत्कर्मणा करोति यत्कर्मणा करोति तेन अभिसम्पद्यते इति शब्दशुद्धिश्च व्याकरणेनैव सम्भाव्यते। अतएव व्याकरणस्य परमपावनत्वं दर्शनत्वं छाङ्गिये क्रियते। तेषां हि सामर्ग्यजुषां पंक्तिं महर्षयो व्याकरणं निराहुः। व्याकरणं न केवलं भावशुद्धि साधनम् एवापितु शब्दब्रह्मशोधक शब्दब्रह्मावाप्ति साधनं च वर्तते। तो शब्दब्रह्म साधनं तु शाब्दे ब्रह्मणि निष्णातः परब्रह्मादिगच्छति। अस्यापि कथयिष्यामि यत् तदेव तस्यैक्यमेव शब्दज्ञानमेव शब्दब्रह्ममेव प्रमुखं ब्रह्म। तथापि तद्ब्रह्म या भगवता भर्तृहृणा शब्दसंस्कारः शब्दब्रह्म प्राप्ति साधनत्वेन निरूप्यते। शब्दसंस्कारः किमस्ति? यदा संस्कारः पूर्वं भवति तथा तत्रापि सप्तऋषीणां तत्र चेत् अरुन्धती न्यायः अस्ति। अरुन्धतीं दर्शयितुं तत्र पूर्वं सप्तऋषीणां पङ्क्तिः दर्श्यते। तथैव अत्र संस्कारः पदेषु सर्वेषु वर्णानां शब्दानां पदानां वाक्यानां तत्र ज्ञानं भवेत्। तदर्थं पूर्वं संस्कारः क्रियते। तर्हि यः शब्दसंस्कारः सा सिद्धि परमात्मनः तस्य प्रवृत्तितत्त्वज्ञस्तद् ब्रह्मामृतमश्नुते एतदुक्तं। तस्माद् यः शब्दसंस्कारः सा सिद्धिः परमात्मनः तथैव शब्दसंस्कारः यः क्रियते पूर्वं तो शब्दसंस्कारः परमात्मनः सिद्धये इव तस्य प्रवृत्तितत्त्वज्ञस्तद् ब्रह्मामृतमश्नुते। यः प्रवृत्तितत्त्वज्ञः अस्ति स एव तद् ब्रह्मामृतम् अश्नुते ब्रह्म ज्ञायते। तेन व्याकरणस्य परमवैदुष्य आधायकत्वमपि अस्ति। न केवलं तु अज्ञयोरेव व्याकरणं प्रशस्यते अपितु विविधशास्त्रपारदृश्यभिवत्तल्लजैरपि इदम् अभिनन्द्यते। काव्यशास्त्रतत्त्वज्ञ यः मूर्धन्यः काव्यप्रकाशकारः मम्मटः अपि तस्य वैयाकरणानां
तत्त्वज्ञतां प्रतिपादयन् विविधाः दार्शनिकाः अपि भाषाशास्त्रज्ञाः अपि वैयाकरणानां सर्वत्र प्रशंसाम् अकुर्वन्। तर्हि अस्य शास्त्रस्य किमस्ति महत्त्वम् इति भवन्तः सर्वे जानन्ति। तत्र शब्दब्रह्मणः ज्ञानं यद् तत्र कृतं तत्र पूर्वमहं कथयामि यत् भर्तृहरिः यत् वाक्यपदीये ब्रह्मकाण्डे कथयति तथा पूर्वं व्याकरणे यथा अन्येषां दर्शनत्वमस्ति तर्हि प्रमाणं परमं श्रुति प्रमाणमेव दर्शनानां मुख्यः विषयः। तर्हि व्याकरणमपि दर्शनमस्ति। शब्दब्रह्म सिद्धिः शब्दब्रह्मणः ज्ञानं शब्दब्रह्म साक्षात्कारः तस्य उद्देश्यः तस्य उद्देश्यं फलं यदपि अस्ति। तर्हि तत्रापि प्रमाणानि अपि सन्ति। तो कानि कानि प्रमाणानि तत्र सन्ति किञ्चित् पूर्वं वच्मि। तत्र यथा अस्माकं भारतीयदर्शनेषु सांख्य न्याय वैशेषिक मीमांसा योग वेदांत इत्येतानि षड्दर्शनानि आस्तिकानि तथा च चार्वाक जैन बौद्धादि भेदोपभेद सहितानि षड्दर्शनानि नास्तिकानि प्रसिद्धानि। तत्र तथैव व्याकरण दर्शनमपि श्रुतिमूलकं प्रसिद्धं दर्शनम् अस्माकं गुरुवर्याः आचार्याः प्रातस्मरणीयाः अभिनवपाणिनिकल्पाः स्वर्गताः अस्माकं गुरुवर्याः प्रोफेसर श्री रामप्रसाद त्रिपाठी महाभागाः अतीव श्रद्धया एतत् व्यक्तं कुर्वन्तः आसन् यद् व्याकरणदर्शनमपि अस्माकम् अतीव आवश्यकं बहु सुप्रतिष्ठितं वर्तते विद्यते। आचार्य श्री भर्तृहरिणा अस्य दर्शनत्वम् इव आगमत्वमिव अपि सम्मन्यते। कथं तर्हि तत्र दर्शयितुं शक्यते। तत्र आगम विषये वाक्यपदीये एव तत्र द्वितीये अध्याये उच्यते का यः पतंजलि शिष्येभ्यो कथमस्ति दर्शनम् आगमत्वमपि व्याकरणस्य दर्शनत्वमपि व्याकरणस्य। तत्र गुरुवर्याः कथयन्तः आसन् किं यः पतंजलि शिष्येभ्यो भ्रष्टो व्याकरणागमः तत्र लिखितं वाक्यपदीये काले सदाक्षिणात्येषु ग्रन्थमात्रे व्यवस्थितः पर्वतात् आगमं लब्ध्वा भाष्य बीजानुसारिभिः सनीते बहुशाखत्वं चन्द्राचार्यादिभिः पुनः न्याय प्रस्थान मार्गास्तान् अभ्यस्य स्वं च दर्शनं प्रणीतो गुरुणा अस्माकम् अयमागम संग्रहः। तत्रोच्यते भर्तृहरि प्रज्ञा विवेकं लभते भिन्नैरागम दर्शनैः कियद्वा शास्त्रमुन्नेतुं स्वतर्कमनुधावता। ते भवन्तः द्रष्टुं शक्यन्ते वाक्यपदीये। तर्हि दर्शनेषु आगमेषु च सर्वत्र मानाधीनैव मेय सिद्धिर्विहिता वर्तते। अतो अत्र व्याकरण दर्शनेपि प्रमाणमीमांसा अवश्यं साधनीया। तदैव ब्रह्ममीमांसा शब्द ब्रह्ममीमांसा सफली भविष्यति। अतएव इतः पूर्वं सामान्यं लक्षणं प्रमाणस्य भेदाश्च नाना दर्शनसम्मताः प्रदर्श्यन्ते सूक्ष्मतया। तत्र तदवति तत्प्रकारको अनुभवः प्रमा तत्करणं प्रमाणम् इति न्याय दर्शन सम्मतं प्रमाण सामान्य लक्षणम्। अनधिगत अबाधितार्थ विषयकं ज्ञानं प्रमा तत्करणं प्रमाणम् इति मीमांसा दर्शन सम्मतं प्रमाण सामान्य लक्षणम्। अनिर्ज्ञातार्थ विषयकं
संभावित सकल धर्म प्रकारकं ज्ञानं प्रमा तत्करणं प्रमाणम् इति व्याकरण दर्शन विदाम अभिमतं प्रमाण सामान्य लक्षणम्। पुनः पश्यन्तु अनिर्ज्ञातार्थ विषयकम्। यः विषयः पूर्वं ज्ञातं नास्ति तत्र निःशेषेण अनिर्ज्ञातम् अर्थः विषयः यस्य अनिर्ज्ञातार्थ विषयकं संभावित सकल धर्म प्रकारकं ज्ञानं प्रमा तत्करणं प्रमाणम् इति अस्माकं व्याकरण दर्शन विदाम अभिमतम्। एतत् प्रमाण सामान्य लक्षणम्। अथ च प्रमाणम् कति प्रमाणानि तर्हि तत्र चार्वाकाः प्रत्यक्षम् एव एकं प्रमाणं मन्यन्ते। अनुमानं तु प्रमाण पदवीं नाधिरोढुमर्हति एतेषां मते। यतश्च अनुमानं व्याप्तिज्ञानं तच्च यत्र यत्र धूमस्तत्र तत्राग्निः इति सार्वदेशिकं धूमम् अग्निं च विषयीकरोति। तादृशस्य धूमादेश्च ज्ञानं प्रत्यक्षात्मकम् असम्भवमेव। आनुमानिकं चेत् तर्हि अनवस्था दोषः। आप्तवाक्यं शब्दोऽपि न प्रमाणं भवितुमर्हति। श्रवणेन्द्रियेण गृह्यमाणेन तद्वाक्यरूपेण अर्थबोधः स्वत एव संजायते। काकतालीयन्यायेनेति सिद्धान्तयन्ति तन्मतानुयायिनः। अनन्तरं बौद्ध वैशेषिक दर्शनाचार्याः प्रत्यक्षेण सह अनुमानमपि प्रमाणं स्वीकुर्वन्ति। ते कथयन्ति मा भूत् सकल धूमाग्नयोः एकत्र धूमाग्नयोः प्रत्यक्षादिकं भूयो दर्शनेनैव व्याप्तिज्ञानं सुगमं न च व्यभिचार संशयः। व्यभिचार संशयः अपि नास्ति। तर्हि धूमाग्नयोः कार्यकारणभावस्य प्रत्यक्षेण तत् चक्षुषा सुसाध्यत्वात् शब्दस्तु प्रत्यक्षानुमान सिद्धार्थबोधक इति न स्वतन्त्रं प्रमाणम् अपितु अनुमान विधेयैव इति ते सिद्धान्तयन्ति। सांख्य योग दर्शने द्वे अपि शब्दानामपि मंत्र ब्राह्मणात्मक वेदानाम् आप्तोक्तानां प्रामाण्यं स्वीक्रियन्ते। एते द्वे अपि स्वीक्रियेते। सांख्य योग दर्शने द्वे अपि प्रत्यक्षम् अनुमानं तत्र शब्दानामपि शाब्दं प्रमाणमपि स्वीकुर्वन्ति। तो अतः प्रत्यक्षानुमान शब्दाख्य प्रमाण त्रितयवादिनः सांख्य योग दर्शनाचार्याः। त्रितय प्रमाणं किं? प्रत्यक्षम् अनुमानं शब्दं। ते प्रत्यक्षानुमान शब्द प्रमाण त्रितयवादिनः एतं सांख्य योगाचार्याः। तर्हि प्रमाणभूताः प्रमाणमेव उरडीकृतवन्तः सर्वं किमपि नैयायिकाः ये प्रमाणभूताः गवय पदार्थे गवय पदीय शक्तिग्रहार्थं गो सादृश्य ज्ञानेन उपमानमपि प्रमाणम् इति प्रत्यक्षानुमान उपमान शब्दास् चत्वारि प्रमाणानि स्वीकुर्वन्ति। अथ च मीमांसक विशेषाः प्राभाकराः दिवा अभुञ्जानं देवदत्तं स्थूलं दृष्ट्वा रात्रिभोजनम् अवश्यम् इति कल्पयन्तः अर्थापत्तिमपि पंचमं प्रमाणं स्वीकुर्वन्ति। स्थूलोऽयं देवदत्तः दिवा न भुङ्क्ते इति कृत्वा
तत्र किं जातं किमस्ति प्रचलति यतो हि मध्ये किमपि आगतमस्ति तर्हि चेत् ध्वनिः न आगच्छति ध्वनिः समागच्छति चेत् मध्ये लेखनीयं तत्र अस्य प्रयोजकाः संयोजकाः राजकुमार महोदयाः सर्वेपि विद्वांसः प्रणमन्ते मध्ये लेखनीयं तत्र च यथा च मीमांसकाः भट्टमतानुयायिनः अद्वैतवेदान्तिनः अध्यात्मवित्ताश्च यथा यक्षस्तथा बलिः तत्र किमपि अग्रे न लिख्यते पुनः अग्रे जातं भवतु इति न्यायेन अभावज्ञानार्थम् अनुपलब्धिमपि षष्ठं प्रमाणं स्वीकुर्वन्ति पौराणिकाः संभवम् ऐतिह्यं च स्वीकृत्य प्रत्यक्षानुमानोपमान शब्दाः अर्थापत्ति अनुपलब्धि संभव ऐतिह्यानि अष्टौ प्रमाणानि उररीकुर्वन्ति चेष्टासहितानि एतानि नव प्रमाणानि तान्त्रिकाः मन्यन्ते किन्तु व्याकरणदर्शनविदः पाणिनीयाः प्रत्यक्षम् अनुमानम् अर्थापत्तिः शब्दश्चेति चत्वारि प्रमाणानि एव अंगीकुर्वन्ते पुनः प्रत्यक्षम् अनुमानम् अर्थापत्तिः शब्दश्च इति चत्वारि प्रमाणानि व्याकरणदर्शनविदः स्वीकुर्वन्ति अंगीकुर्वन्ति इति सिद्धान्तः अस्माकं व्याकरणस्य अथ व्याकरणदर्शनसम्मतेषु चतुर्षु प्रमाणेषु किं तावत् प्रत्यक्ष प्रमाणम् इति चेदुच्यते तर्हि इन्द्रियार्थ सन्निकर्षजन्या या चित्तवृत्तिः तत् प्रतिबिम्बितं चैतन्यं प्रत्यक्षं प्रमात् तत्करणं प्रत्यक्षं प्रमाणम् इति यथा कूपादिजलं नालिकातो निर्गत्य केदारान् प्रविश्य तदाकारं भवति तथैव तैजसम् अन्तःकरणं चित्तमपि चक्षुरादि प्रणालिकया घटादिदेशं गत्वा घटादिविषयाकारं भवति तस्य इयमेव घटादिविषयाकारिता वृत्तिरिति परिणाम इति वोच्यते सा चेयं वृत्तिर्बाह्यविषयावेदेन बौद्धस्यार्थस्य भवति बाह्यपदार्थाभावे तु बौद्धस्यैव इति विशेषः तो हि अस्माभिः वैयाकरणैः बौद्धपदार्थः स्वीक्रियते अस्यां बौद्धपदार्थः एव अस्यां वृत्तौ चैतन्यस्य प्रतिबिम्बनम् अथवा एनां वृत्तिं द्वारीकृत्य घटादीनां साक्षिरूपे चेतने प्रतिबिम्बनं वृत्तिजन्यफलं प्रकटतारूपा प्रभा इत्युच्यते तत्साधनीभूता वृत्तिः प्रमाणपदेनोच्यते विषय चैतन्यस्य आवरण भंग एव व्यापारः क्वचन वृत्तावपि गौणः प्रमात्व व्यवहारः तदा चक्षुरादीन्द्रियं प्रत्यक्षं प्रमाणं तत्सन्निकर्षो व्यापार इति मंतव्यम् प्रत्यक्ष विषये त्रिविधं चैतन्यम् उपयुज्यते अंतःकरणावच्छिन्नं वृत्त्यवच्छिन्नं विषयावच्छिन्नं चेति तत्र प्रथमं प्रमातृचैतन्यं जीवः द्वितीयं प्रमाणचैतन्यं तृतीयं प्रमेयचैतन्यम् इति व्यवह्रियते तत्र प्रमाणप्रमेयचैतन्ययोरेककाले एकदेशस्थता यदा भवति तदा ज्ञानस्य प्रत्यक्ष व्यवहारः भवति अस्माकं व्याकरण महाभाष्यकारो भगवान् पतंजलिः कथयति यत् मनसा संयुक्तानि इंद्रियाणि उपलब्धौ कारणानि भवन्ति महाभाष्ये तत्र तृतीयानिके द्रष्टव्यम् अत्र उपलब्धौ इत्यस्य प्रत्यक्ष वृत्तौ इत्यर्थः अतएव आत्मा बुद्ध्या समेत्यर्थान् मनो युङ्क्ते विवक्षया इति पाणिनीय शिक्षां व्याचक्षाणेन श्री नागेश भट्टेन आत्मा अंतःकरणं संस्कार रूपेण स्वगतान् तर्हि अर्थान् बुद्ध्या
स्ववृत्त्या समेत्य एक बुद्धि विषयान् कृत्वा तद्बोधनेच्छया मनो युक्तं करोति इत्युक्तं सुष्ठु संगच्छते। लघुशब्देन्दुशेखरे तत्र द्रष्टव्यं। तर्हि भवतु साचेयं वृत्तिर्बुद्धितत्त्वरूपस्य अन्तःकरणस्य विषयाकारिता एव विषय पुनश्च मनो युङ्क्ते इत्यनेन मनसो तदाकारा वृत्तिरिति उच्यते। तत्र प्रत्यक्षस्थले इन्द्रियद्वारा मनसो विषयेण सह संयोगोऽपि नियामकः, परोक्षस्थले तु तमन्तरैव बौद्धपदार्थाकारा मनसो वृत्तिर्भवति इति विशेषः। यद्यपि अत्र व्याकरणदर्शने प्रत्यक्षोत्पत्ति विषयक्रम सांख्यदर्शनीयः क्रम एव समादृतः, तथापि वेदान्तदर्शनीयक्रमेऽपि श्रद्धा अस्त्येव इत्यस्माकं गुरुवर्याः स्वर्गीयाः श्रीरामप्रसाद त्रिपाठिवर्याः आधुनिक पाणिनिकल्पाः उक्तवन्तः। शाब्दिकनये महद् अहंकार चेष्टा भिन्नत्वे सति प्रतिशरीरम आत्मतत्वानुमापकत्वम् इंद्रिय सामान्य लक्षणं घटादि विषयके प्रत्यक्षे जननीये आत्मबुद्ध्यहंकार मन इंद्रिय विषयाणां षण्णां सन्निकर्षो व्यापारतया सम्मतः। सुखादि विषयके प्रत्यक्षे चक्षुरादीनाम् अयोगात् पंचानामेव आत्म विषयके तु चतुर्नामेवेति विशेषः। अत्र दर्शने शब्दस्य द्वे स्वरूपे व्यंजकं व्यंग्यश्च अनित्यं नित्यञ्च ध्वनिः स्फोटश्चेति। तत्र ध्वनिरूप शब्दस्य प्रत्यक्षे तेन सह श्रोत्रेन्द्रियस्य समवायः संबन्धः श्रोत्रस्य आकाशरूपत्वात् ध्वनिरूप शब्दस्य गुणत्वात् स्फोटात्मक शब्दस्य श्रावण प्रत्यक्षे तो स्वसमवेत ध्वनि स्वसमवेत तादात्म्यं संबंधः न सोऽस्ति प्रत्ययो लोके यह शब्दानुगमादृते अनुबुद्धमिव ज्ञानं सर्वं शब्देन भासते सर्वं शब्देन भाषते इति सिद्धांतेन चाक्षुषादि प्रत्यक्षे तो स्वसंयुक्त घटादि विशेषणता स्वसंयुक्त विशेषणता सन्निकर्षो ज्ञातव्यः। तत्र प्रत्यक्ष हेतुतया न्याय दर्शन सम्मतानां त्रयाणां लौकिक सन्निकर्षाणां शब्दशास्त्रज्ञैः समादरो न क्रियते। उच्यते च श्री नागोजी भट्टेन प्रथमतो बालस्य यद्यपि विशेष व्यक्तावेव शक्तिग्रहः तथापि आवापोद्वापन्यायेन आनयनादिकं दृष्ट्वा पूर्वं जातशक्तिग्रहस्य जात्याश्रयमात्रे व्यवस्थितिरिति तत्त्वम्। एवञ्च तदर्थाश्रित जात्यादिरूपं सामान्य धर्मं द्वारीकृत्य तदाश्रयीभूत सकल व्यक्तीनां बोधः सम्पादयितुं सुसकः इति। तदिदं प्रत्यक्षं घ्राणजादिभेदैः षड्विधमपि निर्विकल्पक सविकल्पक भेदाभ्यां द्विविधं भवति। ते मन्ये समाकं प्रमाणभूतं प्रत्यक्षम् अनुमानं तथैव अर्थापत्तिः शब्दश्च। शब्द प्रमाणं शब्द ब्रह्म विषये अस्माकम् अस्ति तदा प्रमाणानां यथा वर्णनं कृत्वा तत्र शब्द विषयेपि तो हि संसारो यः अस्ति तो नैयायिक मते तो किमस्ति तत्र यः पूर्णः संसारः अस्ति संसारस्य यावत् व्यवहारः अस्ति सा शब्दं विना नैव भवितुम् अर्हति।
तो व्यवहारः अपि अतः पारमार्थिकमपि यदपि सर्वं ज्ञानरूपं सच्चित् ज्ञानरूपं यद् ब्रह्म वर्तते तत् शब्देनैव ज्ञायते। अतएव शब्दव्यवहारः अनादिः अयं संसारः अपि शब्दव्यवहारः अपि अनादौ च तस्मिन् शब्दव्यवहारोऽपि अस्माकम् अनादिः। सोऽयं शब्दः अस्य किं लक्षणम् एतद् जिज्ञासा भवति। तत्र श्रोत्रग्राह्यत्वे सति गुणत्वम् अर्थप्रत्यायकत्वं वा शब्दस्य लक्षणं भवितुम् अर्हति। नैयायिकमते तु श्रोत्रग्राह्यत्वे सति गुणत्वं शब्दस्य लक्षणं स्वीकृतमस्ति। श्रोत्रग्राह्यो गुणशब्दः इति जानन्ति। तेषां मते तु अर्थबोधनाय शब्दप्रयोग इति सिद्धान्तेन व्यवहारः प्रयोजकशाब्दबोध जननाय शब्दप्रयोगः आवश्यको भवति। तत्र प्रयुक्तैः सर्वैरपि शब्दः अशब्दैः न भवति। विशिष्टः शाब्दबोधः किन्तु श्रावण प्रत्यक्ष विषयतावच्छेदक धर्मावच्छिन्नैः कैश्चिदेव शब्दैः न तु अथवा भूतैरपरैः शब्दैः इति तद्वज्जन्य तत्पदजन्य तद्विषयक शाब्दबुद्धित्वावच्छिन्नं प्रति तत्पदनिष्ठ वृत्तिज्ञानाधीन तत्तदर्थ विषयकोपस्थितिः कारणम् इति कार्ये कारणभावः निश्चीयते। एवञ्च श्रोत्रगृहीतैरेव शब्दैः अर्थबोधो भवति। तेन श्रोत्रग्राह्यस्यैव शब्दत्वमायाति। तेषाम् अयमाशयः मुखान् निःसृता ध्वनये एव शब्दाः त एव वृत्त्याश्रयतया स्वीक्रियन्ते स शब्दो अनित्यः। तर्हि ध्वनिशब्दः यः अस्ति सनास्माकं स तु संस्कारार्थमेव व्यवहारार्थं स अनित्यः शब्दः। परञ्च वास्तविकः यः शब्दः अस्ति स्फोटरूपः यः प्रकाशते तत्र यः शासनालाङ्गूलकुकुटखुराणि खुरविषाण्यर्थ विषाणीनां सम्प्रत्ययो भवति। सम्प्रत्ययः ज्ञानं भवति। तत्र प्रकाशकः यदि प्रकाशकः यः शब्दः अस्ति स्फुटति अर्थः प्रकाशते यस्मात् तो सिद्धान्तरूपेण सा स्फोटः शब्दब्रह्म तद्विषये अस्माभिः कथयिष्यते। तत्र तेन सा किन्तु या वृत्त्याश्रया ध्वनया ये शब्दाः श्रूयन्ते ते ध्वनिरूपः शब्दः वृत्त्याश्रयता यः स्वीक्रियते स शब्दः अनित्यः। एतदनित्यत्वज्ञापकानि च तत्त्वानि तेषां सन्ति। सांख्याः वेदान्तिनश्च घट इत्यादौ घकारादि वर्णाः समुदिताः वाचकाः इति मन्यन्ते। एकं पदं वाक्यम् एकम् इति व्यवहारश्च वर्णसमुदायः विषयकः। वर्णसमुदायस्य पदवाक्याभिधेयस्य न स्वरूपतो वाचकत्वं किन्तु पूर्ववर्णानुभवजनित संस्कार सौकृतचरं वर्ण श्रावण प्रत्यक्षेण विषयीकृतस्य समुदायस्य वर्णादिषु क्रमेणोपलब्ध्यनन्तरम् एकस्मृत्यादि रूपेषु एकार्थबोधकेष्वेव एकः शब्दः इति प्रतीत्युत्पत्तेः न वर्णादयः। तर्हि स्फोटः एव अस्माकं वैयाकरणानां सम्मतः शब्दः अस्ति। तत्र चत्वारि शृङ्गा त्रयोस्य पादा द्वे शीर्षे सप्तहस्तासोऽस्य त्रिधावद्धो वृषभोरुवीति महोदेवो मर्त्यान् आविवेश यदत्र कथितं ततः इताग्रे चत्वारि वा परिमिता पदानि तानि विदुर्ब्राह्मणा ये मनीषिणः। तर्हि एतयोः द्वयोरपि यद् वेदे वा एषा कारिके समागते तत्र महाभाष्यकार भगवान् पतञ्जलिः अपि कृतवान् तेषां तत्सर्वं यत् संस्कारे चत्वारि पदजातानि नामाख्यातोपसर्गनिपाताः अस्ति तत्र उक्तं। तत्र चत्वारि धर्मजातानि एतत् सर्वं प्रक्रियाभूतमस्ति संस्कारभूतं शब्दः। परञ्च वास्तविकः तत्र
अथवा प्रतीत तत्रापि अथवा प्रतीत पदार्थको लोके ध्वनि शब्द इत्युच्यते तर्हि ध्वनि शब्दः इति एतत् संस्कारः ध्वनिः इत्यादि ये अनित्यमेव सः शब्दः अनित्यः केवलं संस्कारार्थं व्यवहारार्थं च प्रयुज्यते वैखरी ध्वनिरूपेण वा युज्यते सा यः शब्दब्रह्म अस्ति यः मुख्यः सा स्फोटरूपः शब्दः येन सम्प्रत्ययः भवति गौर इत्यत्र अथ गौर इत्यत्र कः शब्दः इत्युक्ते किमस्ति येन सासना लाङ्गूर ककुद खुर विषाणिनां विषाण्यर्थरूपं स शब्दः विषाणिनां सम्प्रत्ययो भवति स शब्दः तो तत्र स्फोटः एव तत्र मीमांसकास्तु केवलम् अत्र किमस्ति अस्माकं मीमांसकाः वर्णस्फोटवादिनः तत्र किं कथयन्ति मीमांसकानां मते वैयाकरणाः अष्टौ स्फोटाः तत्र सन्ति परञ्च मुख्यवाक्यस्फोटो स्फोटे निष्कर्षे तिष्ठति इति मतस्थितिः तर्हि यः शब्दब्रह्म अस्ति मुख्य रूपेण तत्र मीमांसकास्तु वर्णस्फोटवादिनः द्रव्यत्वं तेषां मते वाचकावाचकभेदेन शब्दद्वैविध्यं वेरी मृदङ्गादिजन्यध्वनिव्यङ्ग्यो वाचकः ताल्वादिव्यापारजन्यध्वनिः व्यङ्ग्यो वर्णात्मकः वाचकः वर्णा एव समुदिताः पदवाक्याभिधेयाः भवन्ति शाब्दबोधजनकाः वर्णानां यद्यपि प्रत्येकम् अर्थबोधकत्वं नास्ति किन्तु कलश इत्यादौ ककारादि समुदितो भवन् समर्थः सुरागं प्रत्येकमुन्मादशक्तिरहितमपि समुदितं मादकं भवति इति सर्वजनसुज्ञेयं यद्यपि येषां मते वर्णाः नित्याः तथापि मीमांसकानां मते यद्यपि वर्णाः नित्याः तथापि ध्वनिभिः प्रयत्नोत्थैः कदाचित् एवापि विद्यन्ते कदाचिदेव अतएव तस्मात् नास्ति सदा अर्थप्रत्यायकत्वं तेषाम् अतो नित्यत्वे सर्वदैव अर्थप्रतीतिः इति वदन् प्रत्यादिष्टो भवति तत्र व्योमवत्कारणत्वे सति सत्वरूपहेतुना वर्णानाम् अनित्यत्वं साधितं ताल्वादिव्यापाराणां तद् व्यञ्जकत्वमेव न तु वर्णजनकत्वं वैयाकरणमते तु येनोच्चारितेन सास्ना लाङ्गूल ककुद खुरभिषाणिनां सम्प्रत्ययः भवति स शब्दः तर्हि इति यः महाभाष्यकारः उक्तवान् तत्र अर्थप्रत्यायकत्वं तेषामुक्त्या अर्थप्रत्यायकत्वं शब्दसामान्यलक्षणम् इत्येव आयाति अनेन लक्षणेन इदं निश्चीयते यत् येन व्यवहार निबन्धनो अर्थ प्रत्ययः स शब्दः स च अर्थप्रत्ययः न भवितुं शक्नोति वर्णैः तथा हि शब्दानित्यत्ववादिनां मते वर्णानाम् आशु विनाशिततया एतैर्नास्ति वर्णावबोध प्रत्याशा तस्मात् तादृश भाष्य प्रामाण्येन अर्थावबोधजनक समर्थः वर्णातिरिक्तः स्फोट पदाभिधेय स्वीकार्यः अतएव अस्माकं मते अर्थस्फोटन हेतुतया स्फोटः ध्वनिव्यङ्ग्यतया वा स्फोटः एवं भूतः स्फोटः शब्दपदेन गृह्यते स्फोटो हि नित्यः कः स्फुटति अर्थः प्रकाशते यस्मात् तदेव अस्माकं स्फोट इत्यस्य व्याख्या तेव सिद्धान्ते अभ्युपेयते तथा चोक्तम् अत्र अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः अत्र प्रक्रिया इत्यत्र अस्माकं गुरुवर्याः स्वर्गीयाः प्रोफेसर श्री रामप्रसाद त्रिपाठी महाभागाः तेषां मतमासीत् प्रक्रिया प्रकृष्टा क्रिया तर्हि
प्रशब्देन अत्र प्रथमं यद् विवर्तः अस्ति तत्र प्रक्रिया शब्देन तत्र वेदः या पश्यन्ति रूपा अस्ति पश्यन्ति रूपः पश्यन्ति वाचः यत् स्वरूपमति चतुर्विधं तत्र पश्यन्ति नाभिसंस्थिता यदस्ति सा वेदरूपा अस्ति। वेदः एव प्रथमो विवर्तः जगतः। तो शब्द ब्रह्मणः तस्य ब्रह्मणः यः प्रथमः विवर्तः अस्ति। प्रक्रिया जगतो यतः जगतः पश्यन्ति नाम्नः वेदस्य च या क्रिया प्रथमा इति विशेषः अस्ति। तयोः अहं प्रथमम् उक्तवान्। तत्र अस्य अर्थः क्रियते स्म तैः। तर्हि अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं किमस्ति न आदिः अनादिः आदिश्च निधनञ्च ति आदिनिधने न विद्येते आदिनिधने यस्य तत् अनादिनिधनं यस्य आदिरपि नास्ति यस्य निधनम् अन्तमपि नास्ति तो आद्यन्तरहितं विद्यते सः अनादिनिधनं तद् ब्रह्म अनादिनिधनं न विद्येते आदिनिधने यस्य तत् अनादिनिधनम् अनादिनिधनं ब्रह्म तत् शब्द तत्त्वं यत् शब्द तत्त्वम् अस्ति शब्द ब्रह्म तत् यत् शब्द तत्त्वं यत् अक्षरम् अश्नोति तत्र अक्षरं व्यापकं न तत्र नक्षरति इति अक्षरम् अशूं व्याप्तौ तर्हि व्याप्नोति चराचरं सर्वं व्याप्नोति स ब्रह्मणत्वात् ब्रह्म इत्युच्यते। तर्हि तत्रापि अक्षरं नक्षरति इति अक्षरम् अश्नोतिर्वा सरोक्षरं तत्र महाभाष्यकारेण उक्तं। तर्हि किमस्ति अक्षरं नक्षरति इति अक्षरम् अक्षररूपम् अस्ति कदापि अविनाशी अस्ति विनाशरहितम् अस्ति तद् ब्रह्म तस्य किं स्वरूपम् अस्ति शब्द ब्रह्मण। तर्हि अत्र सर्वतः पूर्वमपि एतत् दण्डिनापि यदि उक्तमस्ति तत्सर्वं शब्दस्य महिमा किम् उक्तमासीत् यत् चेत् शब्दः एषः शब्दः नासीत् तर्हि एषः एतत् सर्वमपि जगत् अन्धकारमयं स्यात्। तर्हि भवतु नाम परञ्च अत्र अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः तर्हि तस्य ब्रह्मणः शब्दब्रह्मणः एतत् जगत् विवर्तपादः यथा मीमांसकः अस्माकं वेदान्ते अपि उच्यते तथैव व्याकरणदर्शनेऽपि विवर्तः स नित्यः ब्रह्म नित्यस्फोटरूपः ब्रह्म शब्द ब्रह्म तो अनादिनिधनं आदि निधनरहितः तत्र च अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरम् अक्षरं विनाशी अविनाशी अव्यापकं तत्र अविनाशी तु आगतमेव अत्र अतएव व्यापकम् अश्नोतेर्वा सरोक्षरं यदस्ति अशुं व्याप्तौ जनेन तर्हि अक्षरं व्यापकं सर्वं चराचरं व्याप्नोति तद्ब्रह्म शब्द ब्रह्म यतोहि तद्विना किमपि व्यवहारः संसारस्य संपूर्णस्य जगतः ब्रह्माण्डस्य वा भवितुं न शक्नोति। अतएव अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन तद् ब्रह्म तस्मात् ब्रह्मणः एव सर्वप्रथमं यः खलु विवर्तः तो प्रक्रिया जगतः संसारस्य या उत्पत्तिः
प्रथमोत्पत्तिः तत्र प्रक्रिया प्रथमम् उत्पत्तिः प्रथमोत्पत्तिः तत्र दर्शिता। तो जगतः प्रथमोत्पत्तिः कुतः? तो तत्र विवर्तः प्रथमो विवर्तः तत्र वेदः वेदरूपा पश्यन्ति अनन्तरं मध्यमा आगता जगतः जगतः एषा प्रक्रिया अनन्तरम् उत्पत्तिः वेद वेदात् वेदात् सर्वं प्रसिद्ध्यति। अत एव तेषाम् अस्ति अस्यार्थः अस्याः कारिकायाः विशेषः अर्थः क्रियते स्म गुरुवर्यैः। तर्हि किं विवर्तते अर्थभावेन? तो अर्थभावेन घटपटादिरूपेण संसार नाना रूपेण जगत् रूपेण जगतः प्रक्रिया जगतः उत्पत्तिर्भवति। तो अनन्तरं जाता प्रथमोत्पत्तिः प्रथमो विवर्तः विवर्तते। तर्हि विवर्तः अस्ति एतत् जगत् परञ्च एतत् जगत् द्वितीयो विवर्तः प्रथमो विवर्तः अस्ति वेद। प्रथमो विवर्तः वेदाः खलु इत्येव तेषाम् आसीत्। श्रुतिः एव तेषाम् अभिप्रायः तेषाम् अत्र आशयः तैः कथयन्तः आसन् यत् अत्र प्रशब्देन प्रथमः क्रिया वेदरूपाया पश्यन्ति अस्ति तत्र त्रय्या वेदः त्रय्या वाचः परं पश्यन्त्याश्च यदद्भुतं यत् तत्र त्रय्या वाचः परं पदं तत्र अग्रे भर्तृहरणा यदुक्तम् अस्ति तत्र बहवः कथयन्ति यत्र वैयाकरणानां मते त्रय्या वाचः एव न चत्वारि वाचः तत्र एवं नास्ति। तेषाम् एतदेव कथनमासीत् यत् त्रयी अस्ति यत् वेदत्रयी तर्हि वेद एव प्रथमो विवर्तः। अत्र केवलं कथनं तस्मात् एतत् जगत् भवति द्वितीयो विवर्तः। परञ्च सः शब्दब्रह्म पराख्यं तुरीयं ब्रह्म स्फोटरूपः सः शब्दः अस्माभिः चैतन्यः मन्यते। तत्र त्रय्या वाचः परं पदं परं पदं यदस्ति तत् परब्रह्म स्फोटरूपं तत्र परामाङ्गूलचक्रस्था पश्यन्ति नाभिसंस्थिता। तर्हि यद् वाचः चतुर्विधत्वं चातुर्विध्यं तत्र दर्शितं तत्र यदमेव अनेकतीर्थभेदायास्त्रय्या वाचः परं पदं तो वैखर्या मध्यमायाश्च पश्यन्त्याश्च तदद्भुतं। तो वैखर्या मध्यमायाश्च पश्यन्त्याश्च एतत् सर्वं एतत् कुतः तत्र स्थूलात् सूक्ष्मं प्रति गच्छति। अत्र शास्त्रकारः भर्तृहरिः तत्र प्रतिपादयति। आचार्यस्य एतदेव सम्मतिः पूर्वमेव अनादिनिधनं ब्रह्म अत्र तत्र ज्ञातव्यम्। अत एव एषा व्याख्या अस्याः कारिकायाः व्याख्या विषये अत्र एव प्रथमं प्रक्रिया प्रथमो विवर्तः वेदः तत्र जगतः उत्पत्तिः ततः तस्मात् वा एतस्मात् आत्मनः आकाशसम्भूतः आकाशाद् वायु वायुरग्निः अग्नेरापाद्भ्यः पृथिवी तस्मात् तो पृथिव्यः इमानि सर्वाणि भूतानि भवन्तु जीवाः जन्तवः सर्वे जाताः। तर्हि एतत् यत् प्रक्रियाभूतमस्ति तो एकः एव ब्रह्म यत् भवति सा जिज्ञासते किं कथयति यथा एकोऽहं बहुश्याम प्रजायेय तदा एक एव शब्दब्रह्मणः तत्र स्फोटरूपः खण्डवाक्यस्फोटरूपः शब्दः अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः तदा एतत् तत्र तस्य शब्दब्रह्मणः परब्रह्मणः साम्यम् एकमेव तत् केवलं कथनेन उपाधिभेदः उपाधिका भेदः तत्र अस्ति। अत एव तत्र उच्यते शब्द ब्रह्मणि निष्ठातः परब्रह्मादिगच्छति। तो शब्द ब्रह्म न परब्रह्मयोः ब्रह्मणोः ऐक्यमेव तत्र सम्पादयति। एषा श्रुतिः तत्र
यथा लोके खलु किं भवति तस्मात् स्फोट रूपेण शब्देन ध्वनि अभिव्यक्ति स्वीकारेण स्फोटस्य सदा वर्तमानतया यदि चेत् ध्वनि चेत् स्वीक्रियते तर्हि किं भविष्यति अनित्यः शब्दः कथं तिष्ठेत् सदा तदा ब्रह्मत्वं कथं प्रतिपद्येत् अतएव अस्माकं मते सशब्दः न शब्दः नित्यः कः नित्यः शब्दः स स्फोटरूपः स एव शब्द ब्रह्म अखण्डवाक्य स्फोटरूपः यतोहि ध्वनिरभिव्यक्ति स्वीकारेण स्फोटस्य सदा वर्तमानतया सार्वत्रिकः शाब्दबोधो न भवति स्फोटाभिव्यञ्जक ध्वनिष्वपि शब्द प्रयोगो भवति तथा चोक्तं महाभाष्ये शब्दं कुरु मा शब्दं कार्षीः शब्दकार्ययं माणवकः किमस्ति एतत् इति ध्वनिं कुर्वन्नेवम् उच्यते तस्मात् ध्वनिः शब्दः इति ध्वनिर्व्यङ्ग्य एव शब्दः परञ्च तत्र ध्वनिः व्यङ्ग्यः एव व्यञ्जकस्तु स स्फोटरूपः शब्दः तर्हि ध्वनिव्यङ्ग्यः एव शब्दः स्फोटरूपः ध्वनौ शब्दव्यपदेशात् तादर्थ्यात् यथा दण्डादि संयोगात् भैर्यादिषु उत्पद्यमानाः ध्वनयः उच्यन्ते श्रोत्रेण च गृह्यन्ते तथैव ताल्वादिभिः वायुसंयोगात् उत्पद्यमानाः वर्णात्मकाः शब्दाः अपि ध्वनयः एव श्रोत्रेण च गृह्यन्ते तस्मात् ध्वनि व्यङ्ग्यः स्फोटः अर्थः अर्थप्रत्ययवशात् अनुमीय मान अवयवरहितः एको नित्यो अक्रमश्च अभ्युपेयते स्वाभि स्फोटरूपः शब्दः लोके खलु शब्दार्थ प्रतिपद्यामहे इति व्यवहारो जायते अनेनापि स्फोट सिद्धिः वर्णानाम् अर्थबोध हेतुत्वे शब्दादिते एकवचन प्रयोगो नोपपद्यते स्फोटस्य अभिन्नतया भवति एकत्व व्यपदोषः यदा तत्र वृक्षसमुदायापेक्षया वनमित्येकत्व व्यपदेशवत् शब्दस्यापि वर्णसमुदायपरतया शब्दात् अर्थप्रतिपद्यामहे अर्थम् इत्यत्र शब्दात् एकवचन व्यपदेशो वर्णसमुदायापेक्षया इति न तादृशव्यवहारः स्फोटसाधकः इति कथनमपि नास्ति समीचीनम् आम्राणां वनम् इति प्रयोगदर्शनेन समुदाये व्यतिरेकसम्भवे वनस्य समुदायपरत्वे न किमपि बाधकबीजम् इति अत्र ककारादीनां शब्दः इति समुदाय व्यतिरेकोल्लेख व्यवहारदर्शनेन शब्दस्य समुदायपरत्वासम्भवेन तथा वक्तुम् अशक्यत्वात् भाष्यकारस्य ध्वनिपक्षे अनेकान् दोषान् मनसि निधाय स्फोटरूपमेव शब्दः स्वीकृतवान् चकार यथोक्तं च येनोच्चारितेन शासना लाङ्गूलकुकुर्विषाणिनां सम्प्रत्ययः तथा च यत्र सर्वत्र एवं द्रष्टव्यं तत्र यत् पाणिनि अहम् अत्र किमपि एवमपि वक्तुं शक्नोमि यतोहि तत्र बहवः विषयाः अग्रे वाक्यपदीये ब्रह्मकाण्डे तु शब्दब्रह्मणः एव शक्ति कालशक्तिमुपाश्रिताः तर्हि औपाधिकभेदाः तत्र शक्तयः अव्याहतकलायस्य कालशक्तिमुपाश्रिताः तो शब्दप्रत्ययः कथं ध्वन्यन्ते कथं विविच्यन्ते एतत् सर्वं उक्तमस्ति तथापि तत्र ज्ञानस्य शब्दत्वापत्तिरिष्यते तत्र ज्ञानमेव शब्दः वायोरणूनां ज्ञानस्य तत्र अग्रे उक्तं भर्तृहरिणा वाक्यपदी एव कि शब्दः कः किं शब्दत्वम् आपद्यते तत्र अन्येषां मतं तत्र वर्णितं वायुरणूनां ज्ञानस्य शब्दत्वापत्तिरिष्यते कैश्चित् दर्शनभेदोऽत्र प्रवादेष्वनवस्थितः किमस्ति
वायोरणूनां वा केचन कथयन्ते यद् वायुरेव माने सा ध्वनिः तत्सर्वं वर्णितम् अस्माभिः किं ध्वनिरूपं यत् तेषां मीमांसकानां मतं ध्वनि यदस्ति नैयायिकानामपि यत् सर्वं वायोरणूनां ज्ञानस्य शब्दत्वापत्तिरिष्यते वायोः अणूनां वा ज्ञानस्य इति त्रयः तो वायुरेव शब्दः निष्पद्यते आपद्यते वा तेषां कथनम् अणवः एव शब्दरूपेण विप्रणमन्ते तेषां केषां नैयायिकानां वैशेषिकानाम् अन्येषां परन्तु ज्ञानस्य तो ज्ञानमेव शब्दरूपं भवति परञ्च अत्र ज्ञानं सच्चित् ज्ञानमनन्तं तो सत्यं ज्ञानमनन्तं ब्रह्म अस्ति तद् रूपमेव शब्दः स्फोटरूपः शब्दः तत्र प्रवादेषु अनुमस्थितः तत्र अनुमस्तादोषः तत्तु अन्यत् सर्वैः ज्ञायते परञ्च यत् पाणिनिः शब्दब्रह्म अद्वैतं विभुनक्ति यस्य वैशिष्ट्यम् अहमत्र साहित्यस्यापि तो साहित्येपि शब्दब्रह्म किमस्ति साहित्यदर्पणे किमस्ति तत्रापि केवल निदर्शनं दातुम् उत्सहेऽहं तत्र समासूक्त्यलङ्कारोदाहरणे पश्यन्तु साहित्यदर्पणे समुद्रतं विद्यते वसन्त तेलका छन्दसा किमुक्तम् यैरेकरूपमखिलास्वपि वृत्तिषु त्वां किं यैरेकरूपमखिलास्वपि वृत्तिषु त्वां पश्यद्भिरव्यय मसंख्यतया प्रवृत्तं लोपः कृतः खलु परस्य लोपः कृतः खलु परत्व जुषो विभक्ते तैर्लक्षणं तव कृतं ध्रुवमेव मन्ये तत्रापि साहित्यकारः दर्पणकारः अपि साहित्यदर्पणकारः विश्वनाथाचार्यः अपि एवं वर्णयन्ति व्यासदेवः अपि तत्र शब्दब्रह्मणि निष्णातो महाभारते तं स्तौति महाभारते उक्तवान् शब्दब्रह्मणि निष्णाते परब्रह्माधिगच्छति तर्हि अभर्तृहरिणा तु यद् अस्माकं भर्तृहरिणा यदुक्तम् अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः अस्य व्याख्या मया तद्गुरुणा गुरुभिः यत् कृतमासीत् तेन न्यायेन संक्षेपेण एव अहं कृतवान् तत्र अस्य कारिकायाः व्याख्यान अयं पाणिनिरपि भगवान् पाणिनिरपि शब्दस्य नित्यत्वात् अर्थभानं तत्र विवर्तमेव आख्याते कथम् अत एव इको यणचि यतो हि भवन्तः वक्तुं शक्यन्ते यत् पाणिनीय व्याकरणं तु पूर्वं जातं इदानीं यत्र मुनिव्याकरणं पाणिनीयं व्याकरणम् अस्ति तत् महर्षि पाणिनिना किं कृतमस्ति किमुक्तमस्ति एतस्मिन् विषये एतत् तु न उक्तम् तत्र अहं कथयामि पाणिनिः अपि तथैव व्याख्यां करोति जानाति यतो हि शब्दब्रह्मणः साक्षात्कारः तथैव शब्दव्यवहारः व्यवहारजगति कथं भवेत् एतदर्थम् अष्टाध्यायी विरचितानि सूत्राणि विरचितानि परञ्च तेषां पारमार्थिकं किमस्ति तदेव गन्तव्यम् अवगन्तव्यं यद् अस्माकं सिद्धान्तः अस्ति यतो हि तत्र नृत्तावसाने नटराजराजो ननादठक्कां नवो पञ्चवारम् उद्धर्तु कामासनकादिसिद्धान् एतद्विमर्शेषु सूत्रजालं तत्र सनकादिसिद्धा ये कृतवन्तः तपश्चर्यां तेषां किं जातं ब्रह्मज्ञानं जातं तत्र पाणिनिः कथं न लब्धवान् शब्द ब्रह्मज्ञानं तर्हि ज्ञानं लब्धवान् शब्द ब्रह्मज्ञानं लब्धवान् अक्षर समाम्नायं लब्धवान् परञ्च व्यवहारजगति कथं
शब्दानां व्यवहारः संस्कारः वा भवेत् एतदर्थं यत् कृतम् अनन्तरं तत्र तेषां सूत्राणां का व्याख्या भविष्यति तर्हि पश्यतु अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः स्फोटरूपः यः विवर्तः शब्दब्रह्मणः विवर्तः शब्दब्रह्म मीमांसायामेव अत्र उच्यते महर्षि पाणिनिः अपि तथैव व्याख्या तथैव कथयति तस्य मनसि तथैव अस्ति कथं यतोहि अस्माकं सन्धौ अच्सन्धव्यौ सर्वप्रथमं यदा इको एणचि इत्युच्यते तत्र किं क्रियते आदेशः क्रियते आदेशः शत्रुवदादेशः भवति तत्र एतद् नास्ति यत् तं हत्वा यतो इकः स्थाने यण् भवति इकः स्थाने यण् स्यात् संहितायां विषये तर्हि इकं हत्वा यणः प्रवर्तते यण आदेशः भवति एतद् नास्ति किमस्ति तस्य तत्र यः हार्दमस्ति तत्र ज्ञातव्यं किमस्ति एतेषु इको एणचि इत्यादि सर्वेषु सूत्रेषु एवमेव ज्ञातव्यं किम् इकस्थाने यण् स्यात् इत्यत्र इका उच्चारणे इकः स्थाने इकः उच्चारणस्थाने यत्र इकः उच्चारणं भवति तत्र यणः उच्चारणं कर्तव्यं तर्हि तत्रापि उच्चारणेपि ध्वनिरूपं न तत्र स्फोटरूपं बुद्धि बौद्धपदार्थः तो तत्र किं कः अर्थः अस्माभिः क्रियते वैयाकरणैः तत्र बुद्धिः एकबुद्धौ यणबुद्धिः कर्तव्या एतदस्ति तस्य सिद्धान्तः इकास्थाने यः स्यात् अस्य अस्ति एक उच्चारण स्थाने तत्र एक उच्चारण बुद्धि स्थाने तत्र एक बुद्धौ यण बुद्धि कर्तव्या तत्र यणः उच्चारणं कर्तव्यं तर्हि यण बुद्धि कर्तव्या इत्यर्थो भवति न तु एकं हत्वा यणादेशो भवति यतोहि आदेशः तत्र उच्यते शत्रुवदादेशः भवति तर्हि तत्रापि सा स्थानं इत्यादि सर्वापि तत्र प्रक्रिया वर्तते भवन्तः सर्वे जानन्ति एव अतएव तत्र अहं बहुना कथयामि केवलं अस्ति अस्माकं तत्र सिद्धान्तः यत् सर्वत्र आदेशे तत्र तस्मिन् तद्बुद्धि एक बुद्धौ यण बुद्धि कर्तव्या एवमेव तथैव यदा तत्र द्वयोः स्थाने भवति तो द्वयोः बुद्धौ एका बुद्धि गुणरूपा बुद्धि एवं गुणबुद्धि तत्र वृद्धिबुद्धि एवं सर्वेपि आदेशाः सर्वे सर्वपदादेशाः साक्षीपुत्रस्य पाणिनेः भवन्तु तो तत्र एक एव धातु तत्र प्रक्रियायामपि अहं कथयामि एक एव धातु ब्रह्मवत् सप्रत्ययादिभिः अविद्याभिः योगेन विवर्तमानः तिङन्तं सुबन्तं इत्यादि पदसमूह रूपं हितकारी जगन्निर्माति तद्धि पदकदम्बकं जगत् अर्हं वन्दे यतोहि यथा ब्रह्म अविद्यायोगेन नाना जगत् भवति एकोऽहं बहुश्याम तथैव धातुरपि यतोहि धातुना प्रत्ययः भवति शब्दनिर्माणं भवति तर्हि तत्र वक्तुं शक्यते भवति तर्हि किं तथैव धातुरपि शप् प्रभृति विकरण प्रत्ययैः तिङाच योगेन तिङन्तं पदं व्यक्तं भवति यदा अविद्यायोगेन तद् एतद् जगत् भवति तथैव एतद् धातुरूपं शब्दरूपम् एतद् जगत् भवति जायते तिङाच योगेन तिङन्तपदं जायते सपाच योगेन सुबन्तपदं सुपाच योगेन सुबन्तपदं जायते एतत् पदं भवति तत् कृत् प्रत्यययोगेन शब्दो भूत्वा प्रातिपदिकसंज्ञया शुभादिप्रत्ययैः सुबन्तं पदजातं जायते इति व्याकरणे धातुरेव ब्रह्मस्थानीयो ज्ञेयः अत्रापि सूक्ष्मतरदृष्ट्या
यदि दर्शनीयं चेत् तदा तदपि स्फुटं ब्रह्मत्वं संगच्छते। सम्यक् पश्यन्तु, यथा तत्र जगति चेतन जडभावो विद्येते, जंगमाः प्राणिनः साक्षादेव ब्रह्मरूपिणः। कथम्? अनेन जीवेनात्मना प्रविश्य नामरूपे व्याकरमाणि। किमस्ति? अनेन जीवेन आत्मना प्रविश्य नामरूपे व्याकरमाणि इति चेतनात्मकं ब्रह्म। जगच्च जडात्मकं भवति। भूमिरापो नलो वायु खं मनो बुद्धिरेव च अहंकार इति यं मे भिन्न प्रकृतिरष्टधा इति परंपरया ब्रह्म जडात्मतां गच्छति। तथैव धातुरपि साक्षात् तिङन्तपदं भवति। सुबन्तं पदं तु धातुतः कृदन्तं भूत्वा पश्चात् प्रातिपदिकतया भवति इति जडं तत्। परञ्च यत् अखण्डवाक्यस्फोटं ब्रह्मरूपः शब्दः अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं तदेव ज्ञातव्यं। तर्हि सूक्ष्मतरचिन्तने चेत् एक एव अस्मत् शब्दः तो अनेकतां गच्छति। एक एव सा अखण्ड वाक्यस्फोटरूपः यः शब्दः अस्ति, स्फोटरूपः शब्दः, सः कथम् अनेकतां गच्छति? तथैव अनुभूतं वैचित्र्यं च निर्गच्छति। तथा हि सर्वे जना आत्मानम् अहम् अहम् इति शब्देन बोधयन्ति। शब्द एव ब्रह्म, अहं ब्रह्मास्मि। तत्र किमस्ति? अहं, सर्वे जना अहं ब्रह्मास्मि। तद् अहमपि शब्देनैव सर्वं शब्देन भाषते। तो भवन्तः अनुभूतुं शक्नुवन्ति। अहम् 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 इति कृत्वा सर्वेपि कथयन्ति। तत्र सर्वत्र ब्रह्म वर्तते। शब्द ब्रह्म सर्वत्र वर्तते। तो शब्देनैव बोधयन्ति। यदि द्वौ संगतौ भवतश्चेत् तत्रैकः अहम् आत्मानं वदन् द्वितीयं त्वम् इति शब्देन बोधयति। अहं ब्रह्म, त्वम् अपि ब्रह्म, तत्त्वमसि। किम्? तत्र परस्परम् अहं त्वमिति शब्दद्वयं पदद्वयात्मकं वर्धते। तत्रैव तृतीयश्चेदागच्छेत् तदा स इति पदं तस्य कृते प्रयुज्यते। अहं त्वं स, तो स तत्त्वमसि, स तत्पदं स इत्यस्य बोधकः भवतु। तो तद् ब्रह्म, त्वं तदेव, तो तत्त्वमसि यद् उपदिशति तत्र वस्तुतस्तु सोऽपि अहमेव आत्मानं कथयति। सः अपि यदा स्वयमेव कथयति सः अहमेव कथयति। त्वमपि चेत् कथयति सः अहमपि एव कथयति। तदेव एकमेव ब्रह्म अनेकतां गतं सज्जगत् भवति। जगतः प्रक्रिया जगतो यतः एतस्याः एव कारिकायाः एतस्यैव श्लोकस्य अर्थात् तथा विविधं यदा सर्वम् अपि यद् ब्रह्म तत्त्वमस्ति तद् विविनक्ति एतत् विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। एतत् सर्वमपि जगत् ततः विवर्तते। परञ्च प्रथमो विवर्तः वेदः। तयोः अस्माकं श्रुति प्रमाणं परमं श्रुति। तत्रैव वयमपि श्रुतिप्रमाणका वयं। तो अस्माकम् आचार्यः पाणिनिः, परम पवित्रपाणिः, भगवान् पाणिनिः आचार्यः प्रामुखोपविश्य महता प्रयत्नेन सूत्राणि प्रणयति स्म। वर्णेनाप्यनर्थकेन तत्र वर्णेनाप्यनर्थकेन न भवितव्यं किमियता सूत्रेण इति भगवान् पतञ्जलि
महर्षि पतंजलि वदति एव प्रमाणभूत आचार्यं प्रमाणभूतम् आचार्यं महर्षि पाणिनि भगवन्तं पाणिनिमेव वदति एव। अतएव तत्र यस्य सूक्ष्म दृष्टिरस्ति स पश्यतु तथैव एकमेवाहं पदं त्वं सा तद् इत्यादि विविधतां गच्छति। यस्य सूक्ष्म दृष्टिरस्ति सा एव द्रष्टुं शक्नोति। किम् अलिङ्गे युष्मदस्मदि पूर्वं परस्मात् सा स्त्रीलिंगे सः पुल्लिंगे सा स्त्रीलिंगे इति तत् इति नपुंसकलिंगे इति त्रीणि लिंगानि ते युष्मद् अस्मदि एव भवतस् ततो हि एकविंशतिर्जायते। कथम् एकमेव अहमिति पदं तदेवम् अद्भुतां ब्रह्मवृद्धिस्तयोर्द्रष्टव्या। अहं त्वं सा तत् ते तानि सः तौ ते सा ते ता तं ते तानि इत्यादि अहम् इति पदमेव केवल तत्त्वपदे युष्मद् अस्मदि भवतु नाम रूपेऽपि साम्यं त्वं भूत्वा एकविंशतिधा तर्हि तद्भूत्वा यतोहि सप्तविभक्तयः तर्हि सप्तविभक्तयः त्रीणि वचनानि तथा एकविंशतिर्भवति एकविंशतिधा भवति तद्भूत्वा त्रीणि लिङ्गानि प्राप्नोति। देव तु पदं पद्धत्या दर्शनीयमस्ति। पश्यन्तु अहं त्वं मां त्वां मया त्वया मह्यं तुभ्यं मत्त्वत् मम तव मयि त्वयि इत्येकवचनरूपाणि द्विवचने तु इतोपि सारल्यं तथा हि आवां युवाम् आवाभ्यां युवाभ्याम् आवयोः युवयोः इत्यल अन्ये शब्दाः एव सर्वत्र शब्देनैव व्यवहारः भवति। समस्त ये अहं ब्रह्म ये तो भिन्न भिन्न रूपेण ब्रह्मणा अस्ति। ब्रह्म सर्वत्र ब्रह्म वर्तते स व्यापक रूपेण अस्ति। त एकमेव यदाम्नातं एकमेव ब्रह्म आमनातं शक्ति व्यपाश्रयात्। तो शक्ति व्यपाश्रयात् सा भिन्नं भिन्नं पृथक् पृथक् इति वर्तते उच्यते दृश्यते च नानारूपेण दृश्यते परञ्च एकमेव यदा भिन्नं शक्ति व्यपाश्रयात्। तर्हि तो बहुवचने स्वरूप स्थितिर दर्शनीय अस्ति। वयं यूयं सर्वे अस्माभिः सर्वं इति अद्भुतं साम्य अस्मत् युष्मत् शब्दयोः। तो रूपाणां तदेव दृश्यते। किं वाच्यं व्याकरणस्य ब्रह्मनिरूपणम् एक एव सत्तार्थको भूधातुः दशलकारयोगेन तेषां नवधा प्रत्ययभेदेन नवविधो भवति। एक एव धातुरूपा एक एव धातु भूधातु सत्तात्मकः यतो हि ब्रह्मणः सत्तात्मकः सच्चित् आनन्द तत् सतरूपं भूसत्तायाम् इत्युच्यते। तर्हि सत् एकं सत् विप्राः बहुधा वदन्ति सत्तार्थक भूधातुना तत्र ज्ञातुं शक्यते। तत्र नवधा प्रत्ययभेदेन ततोपि निजादि प्रतिक्रियाभेदेन तदनन्तरं नावधात्वादि प्रत्ययमालाभेदेन ब्रह्मवद् अनन्ततामेव गच्छते। तत्र गुणवृद्धि सम्प्रसारणादि कृत्यमपि यथा धातुरुत्सेयम्। तो तत्र उच्यते सर्वथा ब्रह्मवद् ब्रह्मविद् ब्रह्मयो भवति यथा तथा सर्वथा ब्रह्मवद् गुणवृद्धि सम्प्रसारणादि विवर्तनेन धातुरनन्ततां ऋच्यते इति प्रशंसनीयं व्याकरणदर्शनं पाणिनीयं शालिन्यात्। पश्यन्तु ब्रह्माद्वैतं शब्द शास्त्रस्य एकौ धातुः प्रसृतेर्वा अर्धगौण
अर्थगमनात् किं भवति तिङ्कृत् सुव्योगात् अनन्तत्वमेति ब्रह्माद्वैतं शब्दशास्त्रस्य बोध्यं धातु ब्रह्म प्राश्रितं तिङ् सुबन्तम्। शब्दशास्त्रस्य अष्टकम् एषा ग्रन्थः अष्टाध्यायी ग्रन्थः त्रिलोकी वर्तते। यस्य स्यात् चक्षुः सुपश्यतु। चतुर्दश शिवसूत्राणि अहम् उक्तमेव। चतुर्दश भुवन प्रतीकानि सन्ति। चतुर्दश भुवन प्रतीकानि तिङ्कृत् तद्धित् प्रत्ययाय त्रिलोकी सूचकाः। संज्ञाधिकारो धातु प्रत्ययाधिकारः स्त्री प्रत्ययाधिकारः तद्धित् प्रत्ययाधिकारः संहिताधिकारः अंगाधिकारः पदाधिकारः इति सप्तलोकाः। किं किं वच्मि अत्र पाणिनीयाष्टकं हि विचित्रं जगदेव विद्यते। अत्र आदानं प्रदानं च भवति प्रचलति। जगति एको अन्यस्य साहाय्यं स्वकर्मणा करोति। तत्रैव अष्टके सूत्रम् एकम् अन्यस्य साहाय्यं करोति। एकं सूत्रम् अन्यस्य सूत्रस्य साहाय्यं करोति। अन्येन सूत्रेण सह यथा युगोन इत्यस्य सहयोगम् अन्यानि सूत्राणि कुर्वन्ति। यथा संख्यमनुदेशस्य समानं तत्र संख्यया भवति क्रमः भवति। तर्हि यथा सर्वमेव जगच्चक्रचालनं साधनचक्रं चलति तथैव उपकार्योपकारकभावः प्रचलति। तर्हि अनुबन्धकर्तृकानि तक्षकल्पानि मार्जकतुल्यानि वा मार्जकाः यथा वा अवस्करान् दूरीकुर्वन्ति तथैव अत्र चौधरी स्थाने किम् उपदेशे अजनुनासिक इत्यादि सूत्राणि तस्य लोपः इति मार्जकस्थाने अन्य सूत्राणि अपि तथैव दर्शय। यदर्थं मया पाणि प्रशस्ति तथैव अस्ति। तत्र एवं क्रमणे वेदेषु मंत्राणाम् आनुपूर्वी भवति। व्याकरणदर्शनस्य तत्र किमुक्तं दुष्टः शब्दः तत्रैव दुष्टः शब्दः स्वरतो वर्णतो वा मिथ्या प्रयुक्तो न तमर्थमाह सवाग् वज्रो यजमानं भिनस्ते यथेन्द्र शत्रुस्वरतोपराधात्। वेदेषु तथैव उक्तं मन्त्रोहीना तत्र लिखितम्। अत्र व्याख्यारूपेण तत्र व्याख्यानाय अत्र व्याकरणस्य प्रयोजनं दर्शयितुं परञ्च तत्र मन्त्रोहीनः स्वरतो वर्णतो वा मिथ्या प्रयुक्तो न तमर्थमाह सवाग् वज्रो यजमानं भिनस्ते यथेन्द्र शत्रुस्वरतोपराधात् इत्यादि वैकोणीय गर्रो रोदितास्ते। तथेहाप्यष्टाध्याय्यां सूत्रक्रम भंगे अक्षरमात्रादि वैगुण्येऽपि महान्तो दोषा उद्भवन्ति। ते हि सुदेवीर सूक्ष्मदृशा दृशेलिमाः। अहन्तु अग्रे शब्दानां मीमांसकवर्णित्यत्व वादेन इमे वयं वैयाकरणाः स्फोटसिद्ध्या परा पश्यन्ति मध्यमा वैखरी क्रमेण व्यवहारं वर्तयन्ति इति संक्षिप्तं व्याकरणं दर्शनम् अस्माकं शब्दब्रह्ममीमांसा इत्थं पूजिततरम् एतद् व्याकरणदर्शनम् अस्य अध्ययनम् अध्यापनं बहुभिः विद्वद्भिः सर्वैः क्रियते विद्यते। ततः अत्र विद्वांसः सर्वेपि विद्वांसः प्रणम्यन्ते। ये आगताः शृण्वन्तः अत्र मम किमपि एतद् विज्ञप्तिः विज्ञापनं यत् भवन्तः सर्वेपि माम् अनुगृह्णन्तु। एतत् अशेषशास्त्रमपि तो हि तत्र स्फोटरूपम् अष्टौ स्फोटाः वर्णस्फोटाः पदस्फोटाः तत्र भिन्न भिन्न रूपेण भवन्तः सर्वे जानन्ति। आग्रे किं किं संक्षोभरूपेण किमपि अत्रापि वक्तुं शक्यते। तत्र वैयाकरणभूषणसारे सर्वेषां स्फोटानां वर्णनं विद्यते एव। तत्र तरवाद्यन्तस्तिङ्क्षु अस्ति नामता कृत्स्वस्फुटा
नामार्थयोरभेदोऽपि तस्मात् तुल्योऽवधार्यताम् इति जानन्ति। तत्र आदेशाः वाचकाश्चेत् पदस्फोटस्ततस्फुटः तत्रापि तत्रोक्तं तो घटेन इत्यादिषु न हि प्रकृत्यादिभिधा स्थिता वस्त्रसादाभिः संप्रमोहो हि दृश्यते इत्यादि सर्वम् इति हरे अव इत्यादि दृष्ट्वा च वाक्यस्फोटं विनिश्चेतुम् अर्थे विशिष्ट संबन्धः ग्रहणं चेत् समं पदे लक्षणात् अधुना चेत् तत् पदेऽर्थेऽप्यस्तु तत्तथा। तत्र हरे अव विष्णो अव इत्यादौ पदयोः एङः पदान्तादति इत्येकादेशे सति न तद्विभागः सुज्ञानस्तथा च प्रत्येक पदाज्ञानेऽपि समुदाय शक्ति ज्ञानात् छाब्दबोधात् समुदाये अपि आवश्यका शक्तिः एवं प्रकृति प्रत्ययेषु विशिष्यापि अज्ञायमानो मानेष्वपि समुदाय व्युत्पन्नत्वबोधात् तवाप्य आवश्यकैव शक्तिरिति भावः। वस्तुतः पदैः पदार्थबोध वद् वाक्येन पदार्थबोधः इति पदार्थशक्तिः यतोहि वाक्यार्थबोधः पदज्ञानं तद् पदपदार्थज्ञानम् आवश्यकं तु पदपदार्थज्ञानं यत् कल्पितमस्ति तद् बुद्ध्या यद्यपि अखण्डवाक्य रूपमे अर्थं जनयति तथापि वस्तुतः पदैः पदार्थबोधात् वाक्येन पदार्थबोधः भवति। पदेष्वेव वाक्यार्थशक्तिर्वाक्ये अभ्युपेय इति पदस्फोट वाक्यस्फोटौ व्यवस्थितौ अन्यथा घटः कर्मत्वमानयनं कृतिरित्यादौ तादृशव्युत्पत्तिरहितस्यापि बोधप्रसङ्गः तो घटमान इत्येव पदार्थानाम् उपस्थितौ सत्यपि तात्पर्यज्ञाने बोधाभावाच्च तत्रैव घटकर्मकम् आनयनम् इति बोधे घटार्थक प्रातिपदिकोत्तरं कर्मत्ववाचक विभक्तेस्ततो धातोस्तथा आख्यातस्य समभिव्याहारः कारणम् इति कार्यकारणभाव ज्ञानवतो बोधात् तज्ज्ञानमपि हेतुरिति चेत् तर्हि सिद्धो वाक्यस्फोटः। तर्हि वाक्यस्फोटे इति निष्कर्षः। तर्हि वाक्यस्फोटः घटादि पदार्थावबोधे बोधक्तारोप पदशक्ति ज्ञान कार्यकारणभावस्यैव विशिष्ट वाक्यार्थबोधे पदसमभिव्याहार रूप वाक्यनिष्ठ बोधक्तारोप वाक्यशक्ति ज्ञानस्यापि हेतुत्व कल्पनात्व अर्थोपस्थापक ज्ञान विषय शब्दवृत्ति ज्ञानस्य लाघवेन हेतुत्व शुद्धेः तत्र सर्वं विवेचितमस्ति। तत्र एवमेव मीमांसकानां वेदान्तैकदेशीनां च गतिरित्याह सर्वत्रैव हि वाक्यार्थो लक्ष्य एवेति ये विदुः भाट्टास्तेऽपि थमेवाहुर्लक्षणाया गृहे गतिम्। भाट्टा इति तदनुयायिनां वाचस्पति कल्पतरुप्रभृतीनाम् उपलक्षणं। तत्र वैयाकरणभूषणसारे तत्र स्पष्टम्। तथा च सुतरां तत्समूह रूप वाक्यार्थ ज्ञान संभव इति चेन्न उत्तर स्वर्ण प्रत्यक्ष समये अव्यवहितोत्तरत्व संबंधेन उपस्थित पूर्व वर्णवत्वं तथा तदुत्तर प्रत्यक्ष काल उपस्थित विशिष्ट तद्वर्णवत्वं तस्मिन् सुग्रहम् इति तादृशानुपूर्वी घटित पदत्वस्यैव वाक्यत्वस्यापि सुग्रहत्वात्। अरि इदानीं तत्र अखंड पक्षमाः अखंड वाक्य स्फोटम अतएव सिद्धांत अस्माकं निष्कर्षः ति विभवयन्तु सुधियः पदेन वर्णा विद्यन्ते रोक्तम्
कपदीये पदे यदि पदे न वर्णा विद्यन्ते वर्णेषु अव्यवान च वाक्यात् पदानाम् अत्यन्तं प्रविवेको न कश्चन। तत्र पदे किमस्ति यथा रामः गच्छति पठति गच्छति पचति इत्यादौ तत्र न वर्णाः नातो वर्णसमूहः पदमिति शेषः किं दृष्टान्तव्याजेनाः वर्णेषु अव्यवान च वर्णेषु अपि अव्यवानपि सन्ति तो एकारौकार लकार ऋकारादि वर्णेष्वपि अवयवाः प्रतीयमानाः अपि यथा नेत्यर्था क्वचिदित्येव पाठः अतएव एवं वाक्येभ्यः वाक्ये तर्हि पदे न वर्णा विद्यन्ते वाक्येषु अवयवान च तर्हि अखण्ड एव वाक्यस्फोटः न तत्र पदानि सन्ति न तत्र पदेषु अक्षराणि अव्यवाः वर्णाः सन्ति न सन्ति केवलम् अखण्ड वाक्यस्फोटः वाक्यमेव वाक्यार्थं जनयति तत्र तु केवलं प्रक्रियारूपमेव तत्र भेद वाक्यं पदम् अखण्डमेव न तु वर्णसमूहः तत्र भेदेन न तत्र किमपि भवति न कश्चन भेदः भवति तत्र ब्रह्मरूपः निष्कलः अनादिनिधनम् अस्ति निष्कलं ब्रह्म तत्र प्रपञ्चरूपम् एतत् व्यवहारिकमेव व्यवहारिकता अस्ति तत्र न चैवं वायु संयोगे वाचके किं न स्यादिति वाच्यं प्रत्यक्षोपलभ्यमान ककारादेरेव वाचकत्वस्य अनुभवसिद्धत्वात् तथा च वाचकत्वान्यथानुपत्त्या तदेवेदं पदं तदेवेदं वाक्यं सोऽयं गकारः इति रीत्या इति प्रतीत्या च स्फोटो अखण्डः सिद्ध्यति। कथं तो हि स्पष्टं भामत्यामपि स्पष्टमस्ति तत्र तारत्वादि वायुनिष्ठं वर्णेषु आरोप्यते इत्युक्तं देवादि प्रकरणे तत्र न चैवं यदि मया उक्तं तत्र किमस्ति योऽयं गकारः सोऽयं गकारः इति स्फोटः भवति एतेन गौरित्यादौ गकार औकार विसर्गादि व्यतिरेकेण स्फोटाननुभवात् श्रूयमाण वर्णानामेव वाचकत्वम् अस्तु इत्यपास्तम् तेषां स्फोटातिरिक्तत्वाभावात् यत्तु वर्णानां प्रत्येकं वाचकत्वे प्रत्येकात् अर्थबोधापत्तिः समुदायस्य तु क्रमवताम् आशुत्तरोत्पन्नानां तथैवाभिव्यक्तानां वा ज्ञानम् असंभाव्यमेव पूर्ववर्णानुभव संस्कार सहकारेण एकदा समूहालंबन रूप सकल ज्ञान संभवस्तु सरो रसः जरा राज नदी दीनादि साधारण इत्यति प्रसंगः इति स्फोट एव अखंडो नादाभिव्यंग्यो वाचकः इति कैयटः वदति। तत्तुच्छं पदज्ञान संभवस्योपापादि तत्त्वाद्वर्णानां प्रत्येकं व्यञ्जकत्वं समुदितानां वा इत्यादि विकल्पग्रासाच्च एवं ननु तन्मतेऽपि एवं दोष एवं चलति तत्र शास्त्रार्थः तथापि अग्रे तदेव विशिष्यते यत् तद्ज्ञानमेव अखण्ड वाक्यस्फोट एव निष्कर्षे तिष्ठति एवञ्च किं भवति एतादृश किं व्यञ्जकत्वं पदज्ञान संभवस्य तद्वर्णोत्पादकत्वेन
अभिमत वायु संयोगानां प्रत्येकं व्यञ्जकत्वं समुदितानां वा इति विकल्प वर्णो विकल्प गण संभवादिति चेत् उच्यते प्रत्येकमेव संयोगाभिव्यञ्जकाः परन्तु केचित् गौत्वेन केचित् गौत्वेन औत्वेन केचित् गत्वेन गौः इत्यत्र केचित् गत्वेन केचित् औत्वेन केचित् विसर्गत्वेन वा इत्येकै प्रकारे अत एव वर्णानां तदतिरेकस्वीकारोऽपि उपपद्यते एवञ्च अव्यवहितोत्तरत्वसम्बन्धेन घटत्वं टकारे गृह्यते एतादृश पदज्ञानकारणतायाः अविवादात् परं तु अव्यवहितोत्तरत्वं स्वज्ञानाधिकरणक्षणोत्पत्ति ज्ञानविषयत्वं वाच्यम् अत एव घज्ञानानन्तर विषयत्वरूप आनुपूर्वी इत्यादिर् नैयायिक वृद्धानां व्यवहारः एवञ्च न कश्चित् दोषः एतेन यथा स्थलेषु एक एव स्फोटः नानावा नाद्य घटपदे गृहीतशक्तिकस्य कलशपद शाब्दबोध प्रसंगात् न च तात्पर्याभिव्यक्ते तत् शक्तिग्रह तत् पर्याय श्रवणे अर्थ ग्रहे धीर हेतुः इति वाच्यम् एवं तर्हि तत्र वक्तव्यं तत्र न एवं वक्तव्यम् अन्यथा सति शक्तिग्रहत्वेनैव हेतुत्वे लाघवाच्य तत्र लिखितं तथा अन्यथा तात्पर्यायाभिव्यक्त गत शक्तिग्रहत्वेन तत्वे गौरवात् न द्वितीयः अनंत पदार्थानां तेषां शक्ति चोपेक्ष्य क्लृप्त वर्णेष्वेव शक्ति कल्पनस्य लाघवात् परिमलोक्तम् वास्तवं पर्यायेषु अनेक शक्ति स्वीकारस्य सर्व सिद्धत्वात् अवच्छेदकानुपूर्व्यः प्राक् उपपादनात् इति शब्दकौस्तुभेतु वर्णमालायां पदमिति प्रतीति वर्णातिरिक्त एव स्फोटः अन्यथा कपालातिरिक्त घटात् घट अति प्रसंगाच्च प्रतिपादितम् एवं च पंचकोशादिवत् तस्मात् कल्पनैषा समाश्रिता उपेय प्रतिपत्त्यर्था उपाया अव्यवस्थिताः सर्वे उपेय प्रतिपत्त्यर्थाः एव उपायाः सन्ति तत्र अग्रे ज्ञातव्यम् उपायाः उपायस्य उपायान्तरा दोषकत्वात् तत्र यथा च व्याकरणाभ्यास्य जन्य ज्ञाने वैजात्यं कल्पते मंत्रजन्यम् इव अर्थस्मरणे पदान्तजन्यम् इव ब्रह्मज्ञाने तस्य च ज्ञानस्य यज्ञादीनाम् अन्तःकरणशुद्धाविव शरीरादिशुद्धावुपयोगः साक्षात् परम्परया वा स्वर्ग मोक्षादि हेतुत्वं च तदुक्तं वाक्यपदीये एतत् शब्द ब्रह्म ज्ञात्वा मोक्षमपि यतो हि मोक्षं लभते शब्द ज्ञानानुपादे शब्द शून्यो विकल्पः एतदपि तमर्थक उक्तं तत्र कथं मोक्षः व्याकरणं कथं व्याकरण दर्शनं मोक्षकारकं शब्द ब्रह्म ज्ञानकारकं तद्वारम् अपवर्गस्य वाङ्मलानां चिकित्सितं पवित्रं सर्वविद्यानाम् अधिविद्यं प्रकाशते सर्वविद्यानाम् अधिविद्यं प्रकाशते पवित्रं च विद्यते किं तद् द्वारम् अपवर्गस्य मोक्षस्य द्वारं विद्यते एतद् व्याकरणदर्शनं व्याकरणं वाङ्मलानां चिकित्सितम् अस्ति तर्हि वाचः यद्मलमस्ति तत् चिकित्सितं विद्यते अनेन व्याकरणेन इदमाद्यं पदं स्थानं
इदमाद्यं पदस्थानं सिद्धिशोपान पर्वणाम् इयं सा मोक्षमाणानाम् अजिह्वा राजपद्धतिः एषा अजिह्वा सरला राजपद्धतिः विद्यते। अत्र शब्द ब्रह्म ज्ञानं कृत्वा शब्द ब्रह्मणा सह साक्षात्कारं विधाय सा मोक्षं लभते। स शब्द ब्रह्मविद् ब्रह्मैव भवति शब्द रूपेण। तर्हि सच्चित् ज्ञान रूपेण यद् ब्रह्म निष्कलमस्ति तद्रूपेण च अलीकया प्रकृतिप्रत्यय कल्पनया कथं वास्तवत् स्फोटबोधा तस्य अलीकत्वात् सिद्धेरुक्षमाणत्वात् तत्रोक्ते एवं रेखा गवयन्यायः आदिना न्यायादिना गृह्यते। तत्र स्फोटस्य वर्णजातीयानां नित्यतया ककारोत्पन्न स्यात् न वायुसंयोगनिष्ठ जातेः स्फोटे भाने प्रतीतीनां भ्रमत्वापत्तिच्छेदाः अग्रे चेत् भ्रमः भवेत् तत्र आपत्ति निरासा एव अग्रे उच्यते। कल्पितानाम् उपाधित्वं स्वीकृतं हि परीरपि स्वरदैर्घ्याद्यपि हि अन्ये वर्णेभ्यो अन्यस्य मन्वते। तर्हि एवमेव इत्थं पञ्चव्यक्तिस्फोटाः जाति पूर्वमुक्तं जातिस्फोटाः एव अखण्ड वाक्य जातिस्फोटः एव जाति एव मुख्यं शक्यत्वैव सक्तत्वे जातेर्लाघवमीक्षताम् औपाधिको वा भेदोस्तु वर्णानां तारमन्दवत् औपाधिको भेदः औपाधिकः भेदः अस्ति। औपाधिक भेदमेव आदाय सर्वं एषः जगतः व्यवहारः भवति। जगतो व्यवहारः एवमेव प्रचलति। परञ्च यद् पारमार्थिकमस्ति तद् अखण्डवाक्यजातिस्फोटरूपं शब्दब्रह्म अस्ति। अनेक व्यक्त्यभिव्यङ्ग्या जातिस्फोट इति स्मृता कैश्चिद् व्यक्तय एवास्य ध्वनित्वेन प्रकल्पिताः। तेषां मतमस्ति कैश्चित् जनानां तद् अवास्तवमस्माकं वैयाकरणानां मते तदेव तद् ब्रह्म अस्ति। तदेव शब्द ब्रह्म ज्ञात्वा शाब्दे ब्रह्मणि शब्दे ब्रह्मणि निष्णातः परब्रह्मादिगच्छति यदुक्तं तदेव तद् परं ब्रह्म अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते यत्तभावेन प्रक्रिया जगतो यथा। अत्र जातिस्फोटे यत्रापि अग्रे तो किम् उक्तमासीत् सत्यासत्यौ तुयौ भागौ प्रतिभावं व्यवस्थितौ सत्यं यत्तत्र का जातिर् असत्या व्यक्तयो मताः भवन्तः जानन्ति एव तमेव सत्यान् संस्पष्टयति अग्रे इत्थं निष्कृष्यमाणं यच्छब्दतत्त्वं निरञ्जनं ब्रह्मैव इत्यक्षरं प्राहुस्तस्मै पूर्णात्मने नमः। भट्टोजी दीक्षित विरचितः कारिका अत्र पठ्यते। तत्र किम् उक्तं तत्र व्याकरणभूषणसारे यथा वाक्यपदीये भर्तृहरिः वदति अनादिनिधनं ब्रह्म एतत् ब्रह्म यद् वर्तते तत्र अस्माभिः यत् अनुभूयते तत् साक्षात्कारः क्रियते। तदि साक्षात् अस्माभिः शब्द ब्रह्मणः साक्षात्कारः करणीयः सर्वैः। एवमेव एतदेव लक्ष्यं शब्दं सर्वेण भाषते। शब्दं सर्वं शब्देनैव व्यवहारः भवति। तत्र शब्द ब्रह्म निष्कृष्यतया एतदेव अस्ति यद् आद्यन्तरहितं व्यापकं परब्रह्म तत्शब्द स्वरूपं शब्दरूपं शब्द ब्रह्म वर्तते। तत् तस्य शब्द ब्रह्मणः एतत् सर्वं जगत् विवर्तम् अस्ति। तो विवर्तः जगत्
परञ्च प्रथमो विवर्तः अत्र प्रक्रिया जगतो यतः अस्माभिः गुरुभिः यत् प्रतिपादितं तत् प्रथमो विवर्तः वेदः पश्यन्ति रूप तर्हि अनन्तरं पराख्यं यद् ब्रह्म अस्ति परावाचः परावाचः शब्दब्रह्मणः सकाशात् प्रथमो विवर्तः पश्यन्ति रूपः वेदरूपः अनन्तरं प्रद्वितीयो विवर्तः एतत् सर्वं जगद्घट्पटादि रूपेण यावत् जगदस्ति तत् नाना शब्द रूपेण विवर्तते नाना घटपटादि शब्दार्थ रूपेण तो यः शब्दः सोऽर्थः यो अर्थः सशब्दः तदात्म्यः अभेदः तत्र न कश्चन भेदः प्रतीयमानः इति भवन्तः सर्वे जानन्ति विभवयन्ते एतं निष्कृष्यमाणं यच्छब्दतत्त्वं निरञ्जनम् अलख निरञ्जनं यत् अस्माभिः गुरु गोरखनाथैः अपि प्रतिपादितं निरञ्जनं तत्शब्द ब्रह्म ब्रह्मैव इत्यक्षरम् अक्षरं ब्रह्म प्राहु तस्मै पूर्णात्मने शब्द ब्रह्मणे नमो नमः पुनः पुनः तमेव शब्द ब्रह्मणे नमः सर्वेभ्यो विद्वद्भ्यो विद्वद्वर्येभ्यो यत् श्रुतवद्भ्यो अस्माकं विद्यार्थिभिः वा सर्वैः परञ्च सर्वप्रथमं विदुषां पद्भ्यामहं तर्हि पुष्पाञ्जलिं तत्र प्रणति पुष्पाञ्जलिं निवेदयामि इत्येव उक्त्वा अहं विरमामि यतु शब्द ब्रह्म इति कृत्वा सर्वेषां बहु धन्यवादः अस्माकं अस्य संस्कृत शौर्यं यत् आमुखपटलमस्ति अस्य संयोजकाः मे डॉक्टर राजकुमार महोदयाः अपि धन्यवादार्हाः ते अस्मान् एतत् कृते चिन्वन्तः अतएव तेभ्यः धन्यवादं व्याहरामि अस्मिन् समूहे ये विद्वांसः संयुक्ताः सन्ति श्रुतवन्तः सन्ति ते तान् सर्वान् अहं नमामि प्रणमामि जयतु भारतं जयतु संस्कृतं वन्दे मातरम्।